नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। नमामि देवं परमाव्ययं तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोदध्वबीजरूपम्। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोदध्वबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्यतीतं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनी धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहाव्यकव्यं तथागतिं लोकसदाशिवोय आराधितो यश्च ददाति सर्वं नमामि दानप्रियमीष्टदेवम्। नमामि सो
सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजादीश पुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रितयं यच्छत्। पञ्चामृतैर्गन्धसूधूपदीपै विचित्रपुष्पैर्विविधैश्च मन्त्रैः पञ्चामृतैर्गन्धसूधूपदीपै विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारै सकलोपचारे सम्पूजितं सोममहं नमामि। नमामि शम्भु पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। नमामि देवं परमाव्ययं तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोदध्वबीजरूपम् नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोदध्वबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरी प्रियम
नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं। नमामि पुण्यं सदसद्व्यतीतं नमामि तं पापहरं नमामि। नमामि विश्वस्य हितेरतं तं नमामि रूपापि बहुनी दत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहाव्यकव्यं तथागतिं लोकसदाशिवोय आराधितो यश्च ददाति सर्वं नमामि दानप्रियमीष्टदेवम्। नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजादीश पुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनानां ईक्षार्थमक्षित्रितयं यच्छत्। पञ्चामृतैर्गन्धसुधूपदीपै विचित्रपुष्पैर्गन्धपूरितैः
पुष्पैर्विविधैश्च मन्त्रैः पञ्चामृतैर्गन्धसूधूपदीपैः विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारैः सकलोपचारैः सम्पूजितं सोममहं नमामि। नमामि शम्भु पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। नमामि देवं परमाव्ययं तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोदध्वबीजरूपम् नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोदध्वबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्यतीतं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनी धत्ते यो
विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहाव्यकव्यं तथागतिं लोकसदाशिवोय आराधितो यश्च ददाति सर्वं नमामि दानप्रियमीष्टदेवम्। नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोकं विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजादीश पुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनानाम् ईक्षार्थमक्षिकृतयं यच्छत्। पञ्चामृतैर्गन्धसूधूपदीपै विचित्रपुष्पैर्विविधैश्च मन्त्रैः पञ्चामृतैर्गन्धसूधूपदीपै विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारे सकलोपचारे सम्पूजितं सोममहं नमामि। नमामि शम्भो पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। नमामि देवं परमाव्ययं तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमय
नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं। नमामि पुण्यं सदसद्व्यतीतं नमामि तं पापहरं नमामि। नमामि विश्वस्य हितेरतं तं नमामि रूपापि बहुनी धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहाव्यकव्यं तथागतिं लोकसदाशिवोय आराधितो यश्च ददाति सर्वं नमामि दानप्रियमीष्टदेवम्। नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजादीश पुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रितयं यच्छत्। पञ्चामृत
पञ्चामृतैर्गन्धसूधूपदीपै विचित्रपुष्पैर्विविधैश्च मन्त्रैः पञ्चामृतैर्गन्धसूधूपदीपै विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारै सकलोपचारै सम्पूजितं सोममहं नमामि। नमामि शम्भु पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। नमामि देवं परमाव्ययं तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोदध्वबीजरूपम् नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोदध्वबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्यतीतं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपाप
त्वापि बहुनी धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहाव्यकव्यं तथागतिं लोकसदाशिवोय आराधितो यश्च ददाति सर्वं नमामि दानप्रियमीष्टदेवम्। नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोकं विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजादीश पुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रितयं यच्छत्। पञ्चामृतैर्गन्धसूधूपदीपै विचित्रपुष्पैर्विविधैश्च मन्त्रैः पञ्चामृतैर्गन्धसूधूपदीपै विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारे सकलोपचारे सम्पूजितं सोममहं नमामि। नमामि शम्भु पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। नमामि देवं परमाव्ययं तम् उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि।
नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोदध्वबीजरूपम् नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोदध्वबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्गतितं नमामि तं पापहरं नमामि नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनी धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रतिहाव्यकव्यं तथागतिं लोकसदाशिवोय आराधितो यश्च ददाति सर्वं नमामि दानप्रियमीष्टदेवम् नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि नमामि देवं भवदुःखशोकं विनाशनं चन्द्रधरं नमामि नमामि
राजाधीश पुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रितयं यच्छत्। पञ्चामृतैर्गन्धसूधूपदीपै विचित्रपुष्पैर्विविधैश्च मन्त्रैः पञ्चामृतैर्गन्धसूधूपदीपै विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारे सकलोपचारे सम्पूजितं सोममहं नमामि। नमामि शम्भु पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। नमामि देवं परमाव्ययं तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोदध्वबीजरूपम्। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोदध्वबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं
नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनी धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहाव्यकव्यं तथागतिं लोकसदाशिवोय आराधितो यश्च ददाति सर्वं नमामि दानप्रियमीष्टदेवम्। नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोकविनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजादीश पुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रितयं यच्छत्। पञ्चामृतैर्गन्धसूधूपदीपै विचित्रपुष्पैर्विविधैश्च मन्त्रैः पञ्चामृतैर्गन्धसूधूपदीपै विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारै सकलोपचारे सम्पूजितं सोममहं नमामि। नमामि शम्भु पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। नमामि देवं परमाव्ययं तं उमापतिं
नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोदध्वबीजरूपम् नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोदध्वबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्यतीतं नमामि तं पापहरं नमामि नमामि विश्वस्य हितेरतं तं नमामि रूपापि बहुनी धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रतिहाव्यकव्यं तथागतिं लोकसदाशिवोय आराधितो यश्च ददाति सर्वं नमामि दानप्रियमीष्टदेवम् नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि
नमाम्यजादीश पुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रितयं यच्छत्। पञ्चामृतैर्गन्धसूधूपदीपै विचित्रपुष्पैर्विविधैश्च मन्त्रैः पञ्चामृतैर्गन्धसूधूपदीपै विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारै सकलोपचारे सम्पूजितं सोममहं नमामि। नमामि शम्भु पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि। नमामि देवं परमाव्ययं तं उमापतिं लोकगुरुं नमामि। नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि। नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोदध्वबीजरूपम् नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोदध्वबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि। नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि। नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि। नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ। नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं
कीर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्यतीतं नमामि तं पापहरं नमामि। नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनी धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि। यज्ञेश्वरं सम्प्रतिहाव्यकव्यं तथागतिं लोकसदाशिवोय आराधितो यश्च ददाति सर्वं नमामि दानप्रियमीष्टदेवम्। नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि। नमामि विघ्नेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोकं विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजादीश पुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रितयं यच्छत्। पञ्चामृतैर्गन्धसूधूपदीपै विचित्रपुष्पैर्विविधैश्च मन्त्रैः पञ्चामृतैर्गन्धसूधूपदीपै विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारे सकलोपचारे सम्पूजितं सोममहं नमामि। नमामि शम्भु पुरुषं पुराणं नमामि सर्वज्ञमपारभावं नमामि रुद्रं प्रभुमक्षयं तं नमामि शर्वं शिरसा नमामि।
नमामि देवं परमाव्ययं तम् उमापतिं लोकगुरुं नमामि नमामि दारिद्र्यविदारणं तं नमामि रोगापहरं नमामि नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोदध्वबीजरूपम् नमामि कल्याणमचिन्त्यरूपं नमामि विश्वोदध्वबीजरूपं नमामि विश्वस्थितिकारणं तं नमामि संहारकरं नमामि नमामि गौरीप्रियमव्ययं तं नमामि नित्यं क्षरमक्षरं तं नमामि चिद्रूपममेयभावं त्रिलोचनं तं शिरसा नमामि नमामि कारुण्यकरं भवस्य भयङ्करं वापि सदा नमामि नमामि दातारमभीप्सितानां नमामि सोमेशमुमेशमादौ नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि वेदत्रयलोचनं तं नमामि मूर्तित्रयवर्जितं तं नमामि पुण्यं सदसद्व्यतीतं नमामि तं पापहरं नमामि नमामि विश्वस्य हिते रतं तं नमामि रूपापि बहुनी धत्ते यो विश्वगोप्ता सदसत्प्रणेता नमामि तं विश्वपतिं नमामि यज्ञेश्वरं सम्प्रतिहाव्यकव्यं तथागतिं लोकसदाशिवोय आराधितो यश्च ददाति सर्वं नमामि दानप्रियमीष्टदेवम् नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि सोमेश्वरं स्वतन्त्रम् उमापतिं तं विजयं नमामि नमामि
परमेश्वरनन्दिनाथं पुत्रप्रियं तं शिरसा नमामि। नमामि देवं भवदुःखशोक विनाशनं चन्द्रधरं नमामि। नमामि गङ्गाधरमीशमीड्यम् उमाधवं देववरं नमामि। नमाम्यजादीश पुरन्दरादि सुरासुरैरर्चितपादपद्मं नमामि देवी मुखवादनानाम् ईक्षार्थमक्षित्रितयं यच्चत्। पञ्चामृतैर्गन्धसूधूपदीपै विचित्रपुष्पैर्विविधैश्च मन्त्रैः पञ्चामृतैर्गन्धसूधूपदीपै विचित्रपुष्पैर्विविधैश्च मन्त्रैः अन्नप्रकारै सकलोपचारे सम्पूजितं सोममङ्गलम्।